જાપ કરી આવજો પણ સાથે સાથે ઓમ ગણપતય નમઃ એના પણ જાપ કરી આવજો ચાલો હરિ ઓમ મહા ઓમ સોમો ગોસ્ત એકદાનસ્ત કપિલો ગયકર્ણક લંબોદરશ્ચ વિકટો વિઘ્નનાશો વિનાયક
कल्पे सत्यमेव शिवं दृष्टामि सतीतमे कलियुगे कलिपद्मचरणे पूर्वलोके भारतवर्षे भारतखण्डे जम्बूद्वीपे आर्यावर्तपूर्वदेशे उत्तराखण्डमध्ये इति श्री हरिद्वारक्षेत्रे इति श्री भगवत्यै स्वामिनारायण आश्रमदेवमध्ये दीपालयस्य हिमालयते नः भगवती यत्राद्य महामङ्गल्यप्रदमासुत्तम मासे माघमासे शुक्लपक्षे भौम्यवासे वङ्ग्रविष्टायां शुभपुण्यस्य गोत्रौचारतमर्गोत्रवैमन्मपुलियापुनामवैपुलियापनुषे पतिश्रुति पुरश्रुति स्मृतिः पुराणोक्तः वेदोक्तः शास्त्रोक्तपुण्यफलप्राप्तियर्थे इति लघुरुद्रपूजा इति महारुद्रलघुरुद्र होमात्मकः यज्ञः कर्म पूजा कर्म अहं करिष्ये भद्रायदिनो बीजमाने चन्द्रभद्रायो तन्मे मनः शिवसङ्कल्पमस्तु गोठण भरातो चलरियं अवसरबन्धो ए भूता भूमिसांस्थिता ए भूता भूमिसांस्थिता ए भूता विनकृतारः तेन श्रियन्तो शिवाग्नयः अपविक्रामन्तभूतानि पिशाचा सर्वतोयां सर्वेषां विरोधेन पूजा कर्म समारभे आकाशेन्द्रत्रयपूजका भूर्भुवस्वागतमण्डलदेवताभ्यो नमस्कारामि आत्मेन्द्रपूर्णे जोकरामि पूर्णे जोकराको भगवान शिव महाराज નું ધ્યાન કરી આપો ભૈરવજી નું ધ્યાન કરી આપો ભગવાન હનુમાનજી મહારાજ નું ધ્યાન કરી આપજો ચાલો હરિ ઓમ મહા ઓમ કૃતિ ઓમ જય મહાદેવ ત્રાય મામ શરણાગતમ જન્મ મૃત્યુ જરા વ્યાધિ પીડિતાહં કર્મબંધને इति ही भगवान भैरवजी नो पण सादा ध्यान करी आपजो दिव्यराज सेव्यमान पावनादि पंकजं यालयग्नसूत्र बिंदु शेखरं कृपाकरं नारदादि योगिरुंस वाञ्छितं दिगंबरं काशिकापुरीनाथ कालकटुक भैरवं भजे बार बार वंदना उज्जन के कोटि कोटि के वंदनों में वंदना भूर्भुवस्वः भैरवाय नमः अतुलित बल नामं हेम शैलावदेहं धनुजवन गजानो ज्ञानिनामग्रगुणियं सकलवेदानां वारणानामदेशं रघुपतिर्यवार्तां वादयातं नमामि भूर्भुवस्वः देवताभ्यो नमः महारुद्रदेवताभ्यो नमो नमः कालभैरवाय नमः बृहद्भैरवाय नमः चन्द्रभैरवाय नमः नमस्कारं स्कन्दाकुसुमानीं समर्पयामि नित्यं भगवान गजानन महाराज शिवजी ने आसन अपने वो भाव गए उल्टे जो गान महाराज जो चलो हरि ओम महापूर्वका वेद को सर्वं जदबोधं जजवाव्यं महा उदाने तदमसिये शानो जगदन्नेना धीरो हति गजानन महाराज देवताभ्यो नमो श्रीमन्महागणाधिपतये नमो नमः गजानन महाराज भगवते नमो नमः आसनं समर्पयामि महारुद्रदेवताभ्यो नमः आसनं समर्पयामि भगवान शिवजी ने आसन अपने वो भाव કરી જવાનો છે ચાલો હરિ ઓમ મહા ओम पौरुषा वेदगो सर्वं जदबोधं जजभाव्यामः उदाने तदमसिये शानो जगदन्नेनाधिरो हरि ॐ
भूर्भुवस्वसिद्धिबुद्धिमहागणाधिपतये महारथदेवताभ्यो नमः आसनं समर्पयामि पुत्रयज्ञो पूजका फरीથી પૂજકાત્માને જે ભગવાનને આહવાન કરીને બિરાજમાન કર્યા ત્યારબાદ હાથમાં ફૂલને ચોખા રાખો ભગવાનનું આહવાન ધ્યાન કરી આપો ચાલો હરિ ઓમ મહા ઓમ વંદે દેવ ઉમાપતે સુરગુરુ વંદે જગદકારણં વંદે પન્નગભૂષણં મૃગધરં વંદે વસુનાંગદે વંદે સૂર્યશશાંકપાણિનયनं વંદે મુકુંડપ્રિયં વંદે ભક્તજનાશ્રયં ચ વરદં વંદે શિવાં શંકરં ભૂર્ભુવસ્વઃ महारुद्रदेवताभ्यो नमः ध्यानं ध्यानं समर्पयामि गन्धाकुष्माणिं समर्पयामि पुण्य ચોખા રાખજો અહીંયા દીવો ચાલુ છે દીવાનું ભગવાન સૂર્યનારાયણનું ધ્યાન ક્રિયાપણ છે ચાલો હરિ ઓમ મહા ચંદ્રમા મનસો જાત તક્ષો સૂર્યો જાયત સોત્રાત્વાય સ પ્રાણસમુપાધિનિર્જાયત ભૂર્ભુવસ્વદીપ્નારાયણ દેવતાભ્યો નમઃ ગન્ધાकुष्माणिं समर्पयामि ફરીથી અંદર હાથને ફૂલ ચોખા રાખજો ભગવાન સૂર્યનારાયણ નમો નમઃ કૃષ્ણેન રસાવર્તમાનો નિવેશયન્ના પ્રથમ જહ હિરણ્યેન સવિતાર્થેન દેવો જાતિ ગુણાન પ્રસન્ન સૂર્યભુવશ સૂર્યનારાયણ આકાશમંડલે સૂર્યનારાયણ દેવતાભ્યો નમો નમઃ ગંધાક્ષુષ્માણિં સમર્પયામિ ફૂલ ચોખા વધી આપજો ભગવાનને પગ ધોરાવતો ભાવ કરીને પાણીની ચમચી ધરાવવાની છે ચાલો હરિ ઓમ મહા ॐ केदावानस्य महिमातो जायाजगोरुगः पादोऽस्य विश्वाभूतानि त्रैवादश्यां प्रेदन्ति भूर्भुवस्वसिद्धिबुद्धिमागणाधिपतये नमो नमः वाद्यवाद्यं समर्पयामि બધું ગણપતિ દાન ચડે વાદ્યવાદ્યમ સમર્પયામિ બીજી પાણી ચમચી ભગવાન શિવજીને ચડજો વાદ્યવાદ્ય જલમ સમર્પયામિ ત્રણ પાણી ચમચી બદરાવજો ભૂર્ભુવસ્વ વાદ્યવાદ્યમ સમર્પયામિ વાદ્યવાદ્યમ વાદ્યવાદ્ય સમર્પયામિ અથ આચમન્ય જલમ પાણીની ચમચી ભરી લેજો ભગવાનને પાણી પીવડાવજો ભાવ કરીને ભગવાનને પાણી પીવડાવવાનું છે ओम हरि ओम दसमाचरणं सर्वोदरे च सामाने जगनीरे छन्दागसे जगनीरे दसमाच्यतु दसमाद जायत भूर्भुवस्वसिद्धिमागणाधिपतये नमो नमः आचमनीय जलं समर्पयामि भगवान ने पानी पीवડાવી દેજો બધું પીવડાવી દો ફરીથી પાણીની ચમચી પર ભગવાન શિવજીને પાણી પીવડાવજો ભૂર્ભુવસ્વાસુ મહારુદ્રદેવતાભ્યો આચમનીય જલમ સમર્પયામિ ભૂર્ભુવસ્વ મહારુદ્રદેવતાભ્યો નમો નમઃ આચમનીય જલમ સમર્પયામિ આચમનીય જલમ સમર્પયામિ ત્યારબાદ અંદર ચોખા ચંદન એની અંદર પતરામાં પાણીમાં છે ભગવાન શ્રીનારાયણ ભગવાનને અર્ઘ્ય આપવાનું હરિ ઓમ મહા ઓમ જવાગતમસંકાસ કાશ્યપેય મહાદેવ તમોરે સર્વપાપગના પ્રણતસમે દિવાકર પ્રણતસમે દિવાકર ભૂર્ભુવસ્વસિદ્ધિમાગણાધિપતये નમો સૂર્યનારાયણ બુદ્ધિમર્ગ્યં દત્તં નમઃ થોડું ગણપતિ મહારાજ ઉપર ચડાવજો સિદ્ધિબુદ્ધિ ઉપર ચડાવજો ભગવાન શિવજી ઉપર ચડાવજો ભૂર્ભુવસ્વ સૂર્યનારાયણ પરમાત્માને નમઃ દત્તં નમઃ ફરીથી પાણીની ચમચી ભરી રાખજો અંદર ચંદનનું ટીપું પાડતો ગંધો દક્ષિણાનમઃ ओम पां गंधर्वाग्नस्मामो गदेशोमो राजा विद्वानस्मादोषधं महाभूर्भुवस्व सिद्धिबुद्धिमानाधिपतये नमो नमः गन्धो दक्षिणानमः
शुद्धोदकस्नानं समर्पयामि गन्धोदकस्नानं समर्पयामि गन्धोदकस्नानन्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानं सूर्याचमनीयजलं समर्पयामि पधराव्याब्जो समर्पयामि फरीथी पाणीની ચમચી ભરીને અંદર ચોખા પધરાવી આપજો ભગવાનને અંતરના સ્નાન કરાવ દેવો ભાવ કરી આપવાનો છે ચલો હરિ ઓમ મહા અકોસનાદે કોસુ પ્રેચિતામ પરમપર ગંધસ્તે સોમ વદાર સ્વજિતા ભૂર્ભુવસ્વા સિદ્ધિ કુસુમાના ધીતયે નમો તૃષ્ણાનં સમર્પયામિ તૃષ્ણાનં સમર્પયામિ તૃષ્ણાનં તે શુદ્ધોદકસ્નાનં સમર્પયામિ શુદ્ધોદકસ્નાન સુદાચમની જલમ समर्पयामि फरीथी पाणीની ચમચી લીલો ભગવાનને હે તીર્થોદક સ્નાન કરાવી આપવાનું છે ચલો હરિ ઓમ માં જે તીર્થાની પ્રતરિકાસની ગંગિણ તૈખા કુસસ્રૈવ જલે વદનવાન તન્મસી ભૂર્ભુવસ્વ સિદ્ધિ કુસુમાગણા તીર્થયે નમઃ તીર્થોદક સ્નાનં સમર્પયામિ તીર્થોદક સ્નાનં સમર્પયામિ તીર્થોદક સ્નાનં સુજ્રાસ્મન્ય જલમ સમર્પયામિ પધરાવી આપજો अतः पायस्नानं महा ॐ पायाव्रतवियां पाय ओगदेयो पायोदवियन्तारिक्ष पायोदाः पायसवादे व्रदेजादन्दो मायं महा भूर्भुवस्वति सिमृमागणादिदये नमो वैष्णानं समर्पयामि अधर्याब्जो वैष्णानं समर्पयामि वैष्णानन्दे शुद्धोदकस्नानं महान् બેન તમે એને પંચામૃત ચડાય ને પછી તમારા પાણીની ચમચી બધાવાની તમારા પંચામૃત એ રીતે કરવાનું સર્વરી ઓમ મા ભૂર્ભુવસ્વ વૈષ્ણાનં સમર્પયામિ વૈષ્ણાનંતે શુદ્ધોદકસ્નાન શુદ્ધોદકસ્નાન શુદ્ધાચમની જલમ સમર્પયામિ ફરીથી પંચામૃત ચમચી ભગવાનને તૈના સ્નાન કરી દેવ ભાવ કરી આપવાનું છે ચલો હરિ ઓમ મહા જતિ જ્ઞાનોકારિકમ નચ શિવાય નઃ સુરપિનો મુખા પ્રણ પ્રણ આય ભોગિતારિત ભૂર્ભુવસ્વ શુદ્ધિ સુમાણા દિદયે નમઃ દધિ સ્નાનં સમર્પયામિ દધિ સ્નાનં સમર્પયામિ તમે પર ત્રણ પાણીની ચમચી પધરાવજો એકવાર પંચામૃત પછી ત્રણ પાણીની ચમચી પધરાવજો દધિ સ્નાનં સમર્પયામિ દધિ સ્નાનં તે શુદ્ધોદક સ્નાનં સમર્પયામિ શુદ્ધોદક સ્નાનં આચમની જલમ સમર્પયામિ इति केवल फरीथी पंचामृत चमची भरी लेजो भगवानने રીતના સ્નાન કરાવવાના છે पंचामृत चमची भरी लेजो भगवानने રીતના સ્નાन કરાવવાના છે जल हरि ओम माग्रदं ग्रदपापाना विपदां धौरितद अभिजस्वादिस आदिस उदिजो दिग्विजय स्वाहा भूर्भुवस्व सिद्धि कुसुमाग्ना दिव्ये नमो नमः वेदस्नानं समर्पयामि वेदस्नानं समर्पयामि इति केवल आचमनीयजलं महा वेदस्नानं ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानं आचमनीयजलं समर्पयामि चलो हरि ओम महा पंचानदिया सारसवदे मावेयन्ते ससरः पंचदासोदय भावसरितः भूर्भुवस्व पंचामृतस्नानं समर्पयामि पंचामृतस्नानं शुद्धोदकस्नानं समर्पयामि पंचामृतस्नानं शुद्धोदकस्नानं शुद्धोदकस्नानं सुदाचमनी जल समर्पयामि केवल आचमनीय जलं समर्पयामि यदभिषेकम् आरभ्येतः हरि ओम महा ह्रीं नारदवाचः प्रणम्यं शिरसा दैवा गौरी पुत्र विनायक भगतावास समारे नित्यमायुगमदसीतये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गासं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च
प्रथमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रियसन्ध्या पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं सर्वसिद्धिकरं परं विद्यार्थैर्लभते विद्याधनार्थैर्लभते धनम् पुत्रार्थैर्लभते पुत्रात् मोक्षार्थैर्लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासफलं लभेत् संवत्सरसिद्धं च लभते नात्रसंशयः अष्टेभ्यो ब्राह्मणेभ्यश्च लिखितवाय समर्पयेत् तस्य विद्याभय सर्वगणेशस्य प्रसादतः गणेशस्य प्रसादतः ॐ मृत्युञ्जय महादेवत्राय मां शरणागतं जन्मां मृत्युजराव्याधि पीडितं कर्मबन्धने पीडितं कर्मबन्धने ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवरदानम् उर्वारुकमिव बन्धनाम् मृत्युर्मोक्षीयमामृतात् सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनं उज्जयिन्यां महाकालं धौकालं मल्लेश्वरं परलभ्यां वेदनाथं च जगिन्यां विमसङ्करा सेतुवन्दे तु रामेश्वरं नागेश्वरं दारुकापणे वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारमधुस्नेनं तव शिवालये एतानि ज्योतिर्लिङ्गानि सायंप्रतपठे नरः सप्तजन्मकृतं पापं स्मरेण विनाश्यते भूर्भुवस्सुमादुताभ्यो नमो अमृताभिषेकवस्तु तशुद्धोदकस्नानं महासवेनः सेते सेताक्षरधराय वासवदये कर्णाज्यामा अवलिकता नमो हृदराः पारजन्याः पूर्ववसु गणपतिताभ्यो शुद्धोदकस्नानं समर्पयामि। चलो ओम हरि ओम गंगे जयमुने गोदावरी सरस्वती नर्मदे सिंधुकावरे जलेस्मिन् सन्निधिं कुरु भूर्भुवस्सुमादुताभ्यो नमो अमृताभिषेको शुद्धोदकस्नानं समर्पयामि। चलो अथ वस्त्रोपस्रं महाचोकात्मरक्षो हरि ओम भूर्भुवस्सुमानादिपते वस्त्रोपस्रं समर्पयामि। यज्ञो वेदं महा भगवान सूर्यनारायण भगवान ने बताओ यज्ञ होई हरि ओम कृष्णे निर्जातमानो दिव्यशरणमृतं मृगञ्जः हिरण्येन सुविदादिना देवजाति गुणानि पश्यन्नो भूर्भुवस्सु सूर्यनारायणाय नमो नमः। यज्ञो वेदं समर्पयामि भैरव्यब्जो चिपद्रावजो यज्ञो धूपं आग्रापयामि दीपं दर्शयामि। ओम शिखाण्डानं चन्दनं दिव्यां गन्धाढ्यसमनोहरं मिलेपानं सुराश्रेष्ठं चन्दनं प्रतिगृहीतं भूर्भुवस्सुचन्दनं प्रतिगृहीतं सौभाग्यद्रव्याणि अभिलाञ्च गुलालिञ्च चुवायन्दनमेव च
करिष्यामि। चलरियम वनस्पतिर्वृक्षो गन्धाढ्यो गन्धोत्तमा अग्रेय सर्वदेवानां धूपोय प्रतिगृह्यताम् धूपोय प्रतिगृह्यताम्। आत्मा फूल जो करा जो भगवान दीपनारायण वावन चलरियं महाबोधिपदेव रूपस्त्वं कर्मसाक्ष्यं कर्मतावदत्रस्थिरोत भव भूर्भुवस्दीपनारायण देवताभ्यो नमो नमस्कारं सुगन्धाक्षमाणं समर्पयामि। चलरियं महा ॐ मृत्युं जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मवन्दने हरिः ॐ महा ॐ गणानान्त्वा गणपतिभ्यो हवामहे प्रियाणान्त्वा प्रियपतिभ्यो हवामहे वसो मम आमयानि गर्भध्वमाधवमजासि गर्भदं महः सुशान्तिर्भवतु अथ पीठो परिसंस्थाप्यः कृतीनां गणेश्वरास्मि पापात्मनां कृतदयामहृदये सुबुद्धे देवमापदिं सुरगुरु वन्दे जगत्कारणं वन्दे पन्नगभूषणं प्रभुधरं वन्दे वसुनामदे वन्दे सूर्यसागरनयनं वन्दे मुकुन्दप्रियां वन्दे भक्त नारायण देव की जय। बाधेश्वर महादेव की जय। बेहाथ जोड़े भगवान अग्नि नारायण ध्यान करिए आप जो जालो हरे ओम महा ओम अग्नि
नारायणाय नमो नमस्कारान् नमस्करोमि गुणसदेवताभ्यो नमो नमस्कारान् नमस्करोमि चलो ओम गंधाय नमो नाभ्ये नमो योनि नमो मुंडस्तवरदेवताभ्यो नमो नमस्कारान् नमस्करोमि भूर्भुवस्सुवंशदेवताभ्यो नमो नमः रत्नावरवगे नमस्कारान् नमस्करोमि इति आदारावते वंदनं महा જો આ ઘી લઈને અહીંયા આગળ આવું આપી બરોબર પછી વાત ત્યાં પછી વળતું આમ રાખવાનું એટલે અડાવવાનું નહીં ખાલી इदं प्रजापते नमः इंद्राय स्वाहा इदं इंद्राय नमः अग्नये स्वाहा इदं अग्नये नमः सोमाय स्वाहा इदं सोमाय नमः ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम यानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा मध्यपान्यं सर्व्यं यस्तुक्षाल सर्व्यामि फरीથી 4-5 अवधि આપજો ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा मध्यपान्यं सर्व्यामि यस्तुक्षाल सर्व्यामि मोकल्यात्मने बनावी भोज्यता समर्पयामि वर्धन घंटाग्रमां नमस्कारान् नमस्करोमि अतः ग्रहो ममः इति ग्रहो ममः ओम हरि ओम महागणानान्त्वा ज्ञानवादग्गो हवामहे प्रियाणान्त्वा प्रियवादग्गो हवामहे नीरेणान्त्वा नीरेपादग्गो हवामहे भजो मम आहमजाने गर्भधमा त्वमजासे गर्भधमा ॐ गणपतये स्वाहा ॐ गणपतये स्वाहा ॐ गणपतये स्वाहा ॐ गणपतये स्वाहा हरि ओम महाग्रसने नाराजा समापरदमानो निवेशयन्नः मृदमृत्याञ्च हिरण्यायेन सवेदारदेन देवो जादिभुवनानि वसयन्नः ॐ ह्रीं सूर्याय स्वाहा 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 हरि ओम ॐ हिमन्तेव असवदन्तो सर्वदं महाजतराय महातै जानराजा इन्द्रेन्द्रियाय इमाममुखे भद्रममुखे भद्रमसये विषये खवोमि राजा सोमास्माकं ब्राह्मण नागराजः ॐ ह्रीं चन्द्रमसये स्वाहा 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 ॐ ह्रीं चन्द्रमसये स्वाहा
भौमाय स्वाहा ओम ह्रीं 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 मंगलाय स्वाहा हरि ओम महाउत्पत्य स्वाग्ने प्रादेशाग्रहेणमेषाभूतै सको सृजतामयञ्जमन्सदस्ते अजुदर्विश्वे देवा सज्यमानस्य जीदालः ॐ बुद्धाय स्वाहा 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 हरि ओम महाबृहस्पते आदियदर्जो हरयाद्योमदविभात्य कृतं मज्जनेघं जदिदायत्स वत्सरेता प्रजातादसमा शूद्रावीणाहं देतिधरामः ॐ बृहस्पतये स्वाहा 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 ॐ गुरुवे स्वाहा हरि ओम अन्नात् पारेतोरासां ब्रह्मणा विभावे वक्षराम्बायाः सोमां प्रजापतेः रातेन सत्येन मेन्द्रयां विपानत्वं शुक्रमन्दसहितं कायो प्रेतं माधं ह्रीं शुक्राय स्वाहा ॐ ह्रीं शुक्राय स्वाहा ॐ ह्रीं शुक्राय स्वाहा ॐ ह्रीं शुक्राय स्वाहा ॐ ह्रीं भार्गवाय स्वाहा ॐ सन्नो देवीर्विष्टया वो भवन्तु वेदये संयोरविश्रवन्तनः ॐ सं शनिश्चराय स्वाहा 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 हरि ॐ महाकायानस्सिदरा आभुवदोदये सदा प्रदसखा कया सतिष्ठया प्रेदा ह्रीं ब्रह्मे स्वाहा ॐ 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 ह्रीं ब्रह्मे स्वाहा हरि ओम ॐ केतं गन्नगन्नकेतवे पेशो प्रजा ओपेशदे समुदवीरजायताः ॐ ह्रीं केतवे स्वाहा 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 हरि ओम ईश्वराय स्वाहा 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 ओम ह्रीं उमाय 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 स्वाहा ओम सिद्धाय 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 स्वाहा ओम कृष्णाय स्वाहा
ओम विष्णवे स्वाहा ओम विष्णवे स्वाहा ओम विष्णवे स्वाहा ओम विष्णवे स्वाहा ओम विष्णवे स्वाहा ओम इंद्राय स्वाहा ओम ब्रह्मणे स्वाहा ब्रह्मणे स्वाहा ब्रह्मणे स्वाहा ब्रह्मणे स्वाहा ओम इंद्राय स्वाहा ओम इंद्राय स्वाहा ओम इंद्राय स्वाहा ओम इंद्राय स्वाहा ओम यमाय स्वाहा ओम यमाय स्वाहा ओम यमाय स्वाहा ओम यमाय स्वाहा ओम ह्रीं कालाय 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 स्वाहा ओम ह्रीं चित्रगुप्ताय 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 स्वाहा ओम ह्रीं मग्नाय स्वाहा ओम ह्रीं मग्नाय स्वाहा ओम ह्रीं मग्नाय स्वाहा ओम ह्रीं मग्नाय स्वाहा ओम मदभियः स्वाहा ओम मदभियः स्वाहा मदभियः स्वाहा मदभियः स्वाहा मदभियः स्वाहा ओम पृथिव्यै स्वाहा पृथिव्यै स्वाहा पृथिव्यै स्वाहा ओम पृथिव्यै स्वाहा ओम पृथिव्यै स्वाहा ओम विष्णवे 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 स्वाहा ओम इंद्राय स्वाहा ओम इंद्राय स्वाहा ओम इंद्राय स्वाहा ओम इंद्राय स्वाहा ओम इंद्राणीय स्वाहा ओम इंद्राणीय स्वाहा ओम इंद्राणीय स्वाहा ओम इंद्राणीय स्वाहा ओम प्रजापतये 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 स्वाहा ओम सर्वेभ्यो स्वाहा ओम सर्वेभ्यो स्वाहा ओम सर्वेभ्यो स्वाहा ओम सर्वेभ्यो स्वाहा ओम ब्रह्मणे स्वाहा ब्रह्मणे स्वाहा ब्रह्मणे स्वाहा ब्रह्मणे स्वाहा ओम गणपतये स्वाहा ओम गणपतये स्वाहा ओम दुर्गाय स्वाहा दुर्गाय स्वाहा ओम वायवे स्वाहा वायवे स्वाहा वकासाय स्वाहा वकासाय स्वाहा वज्रभ्यां स्वाहा वज्रभ्यां स्वाहा ओम वासुदेवाय स्वाहा ओम वासुदेवाय स्वाहा ओम वासुदेवाय स्वाहा ओम इंद्राय स्वाहा ओम सर्वबलाय स्वाहा ओम सर्वबलाय स्वाहा ओम सर्वबलाय स्वाहा ओम इंद्राय स्वाहा ओम इंद्राय स्वाहा ओम इंद्राय स्वाहा ओम इंद्राय स्वाहा ओम यमाय स्वाहा ओम यमाय स्वाहा ओम निर्दय स्वाहा ओम निर्दय स्वाहा ओम वरुणाय स्वाहा ओम यमाय स्वाहा ओम यमाय स्वाहा निर्दय स्वाहा निर्दय स्वाहा वरुणाय स्वाहा वरुणाय स्वाहा ओम वायवे स्वाहा ओम वायवे स्वाहा ओम कुबेराय स्वाहा ओम कुबेराय स्वाहा ओम विष्णाय स्वाहा ओम विष्णाय स्वाहा ओम ब्रह्मणे स्वाहा ओम ब्रह्मणे स्वाहा ओम ब्रह्मणे स्वाहा ओम नित्याय स्वाहा ओम नित्याय स्वाहा ओम नित्याय स्वाहा ओम महारुद्राय स्वाहा ओम महारुद्राय स्वाहा ओम महारुद्राय स्वाहा ओम एकादश महारुद्राय स्वाहा देवताभ्यो नमः स्वाहाय देवताभ्यो नमः
नमः ओम नवग्रहमण्डलाभ्यो स्वाहा इदं नमः नवग्रहमण्डलाभ्यो स्वाहा इदं नमः बीजावे यजमानस्य कामापुणास्ते मनोरथ इति छोलाम्बुसोण्डें सिरां साङ्गां साङ्गदते करस्त्रिनयनां सर्वाङ्गभूसावृता नीलासमोद्यते मास्य पाददशकां सेवे यामातोस्त्वपीठे हर कमल जो हन्तो मधुगिरं भूर्भुवस्वः भूर्भुवस्वादिपते गुरुभुवनिये नमो नमः गुरुदेवताभ्यो नमो नमस्कारं दन्ताक्ष्माणं समर्पयामि फूलचुकाय पतिभ्यो भूर्भुव नमस्करोमि चलो मैं सावधान ओम ब्रह्मज्ञामण्डाय वच्चे स्वाहा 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 जसिया बृहस्पतिर् जगन्नामी मान्दानोत्वारिष्टः चलरियो मनोज्योति मंत्रस्य बृहस्पतिरुषिः छन्दः बृहस्पतिर्देवताः हृदये न्यास विनियोगः पाणिनिचण्डिपदयो निजय चलरियो हरि ओम हृदयाय नमः हृदय न्यास बनाओ ओम हृदयाय नमः ओम गुरुशिरसे स्वाहा ओम सोम हरि ओम ओम मनोज्योतिर्जगदामातस्य बृहस्पतिर्जगन्नामीमान्तानोत्वारिष्टं जगन्नगं स्वामिमन्त्रादो विश्वे देवा संयमादयन्नामो प्रतिष्ठा हृदयाय नमः हरि ओम अबोध्याग्ने समिधाजनानां प्रतिधेनु विवाय च विवा प्रपामचियानः भूर्भुवस्वः चलरि ओम भूर्सिर्जे स्वाहा ओम हरि ओम ओम अग्निमूर्धानन्दे हृदयानन्दे अजदानन्दमेघवः पराजिपाजिमत्वा भूर्सिर्जे स्वासिकाय वसुधः हरि ओम मानसो वेदनये मान आयुगिको किमानो मान वीरानन्द्रभामिनो वदेय हविकमन्त सदमिदवा हवामहे कौचाय होमः हरि ओम अग्नेन्द्राम्बराजदे हव्यवः पर्वेदेव आसादयादि नेत्रादुर्वसाग्रसदा चल हरि ओम नेत्रावसदा ओम हरि ओम परमाणदे परमाणाच्छादयादि सोमस्वा नेत्राय अस्त्रा
इति हस्तं प्रक्षाल्यः हरि ओम कवचाय ओम महाविश्वानि देव सवितरधूरिदानि पाणी चमची भरी लेजो चारो ओम विश्वादाक्षरि मंत्रस्य विश्वाऋषि विश्वादेवताग्रहणाक्षन्तः नेत्रद्रव जपे पाठे विनियोगः न्यासे विनियोग भद्रेति रमणि चमची चारो हरि ओम पावत विश्वादां पारिस्पदास्ता पारिस्तानो देवता अन्ये नमो नमः नेत्रोत्रयाय भोषणः इति मन्त्रेण परिलिजो मानस्तो इति मन्त्रस्य परमेष्टि ऋषि जगदम्बिका देवता एको रुद्र देवता एक मन्त्रस्य जपे विनियोगः इति चालो हरि ओम महा इति मन्त्रेण हरि ओम महा मानस्तो वेदनये मान आविगमानो गोगमान अस्वे गोरीरिकः मानो वीरानद्रभामिनो वदि हविगमन्द सात्वनितवावामे न्यासं समर्पयामि इति वदन्त्यामः हरि ओम ब्रह्मार्द्राय नमः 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 ब्रह्मार्द्राय नमो नमः प्रार्थना पूर्वक नमस्कार नमस्कारोमि ओम सावधानः तेरे नादाने रे बादक हवामः गदमामा आहमयानि गर्भध्वमात्वमाजासे गर्भारम्भ ओम गंगमृते स्वाहा हरि ओम महा ओम गायते तिष्ठुभ्यागद्य आनष्टपञ्चासः देहादसनीयाकाकक्षो चेभे सौम्यान्तदवा स्वाहा ॐ दीपालाजा साधकपालाश्रीपालाजा सकटपदाः सुचिर्वे सौम्यान्तदवाः स्वाहा ॐ सहसोमाः छन्दस आवृतः सब्रह्मरेखयः सप्तदेव्याः पूर्वेगामन्तः मनोद्रस्य धीरा अन्वाले धुनोदते दोदतिष्ठज्योतिरं तयमेतं प्रजा सर्वादिशमान्नरते काञ्चनकीर्मक्रियते तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा ॐ जैनेदं भरं भरणं भवक्षपारिग्रहे तमं प्रलयन सर्वं महा जैन जगन्नस्ताय देवताहोदानमे मनः शिवसङ्कल्पमस्तु स्वाहा ॐ जस्मिन् जस्मिन् प्रतिष्ठितनः रथना पापे वायरः जस्मिन् वित्तग् सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा ॐ सभारथैरसवानेव जन्मानुख्यान्नेयादेभिर्वाह जिन इवात्प्रादेयाञ्जदधिराञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा सदाशिवार्पणमस्तु स्वाहा द्वितीयोऽध्याय हरि ओम सहस्रशैरिकामरुगः सहस्राक्षः सहस्रपातः सद्योमिको सर्वतत्र
जानो जदन्नैनादिरोहति स्वाहा गीतामानस्य महिमा तो जाया सबोर्गः पादस्य विश्वाभूतानि त्रिपादस्य मेदन्ति विश्वाः ॐ त्रिपादद्वादपरगः पादस्य यावत् पुनः ततो विगवं विग्वं चासनानसनेय विश्वाः ॐ ततो विराट जायत विराज अधिभोर्गः सजातो अतिर्य तपसा भूमिमदोत्पुरः स्वाहा ॐ तस्मात् जगन्नाथ सद्भवरतः सम्प्रखं मृगताज्यमः पदुल्ता जगरे आयुव्यानारण्यग्राम्यावतसै स्वाहा तस्मात् जगन्नाथ पादरजायामानि जगनेरे छन्दाकाशे जगनेरे तस्मात् अजायत स्वाहा तस्मात् अजायत जगे चोपयादतः गावः जगनेरे तस्मात् अजापय स्वाहा ॐ तान् जगनं बरेगि वृक्षान् मोरभं जातमकरादेन देवा अयजन्त साध्य ऋकयस्य स्वाहा हरिः ॐ महाजलपुरखैण हरिखादेव जगन्मालान्वारं वसन्तोऽजाङ्कृत्वमिदमासरन्तवु स्वाहा ॐ ब्राह्मणस्य मघमासेद्भावराजन्यः केतः ऊरो तदजतवैस्याः पदव्याभ्यस्व अजायत स्वाहा ॐ चन्द्रमा मनसो जहादक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत स्वाहा ॐ नाभ्याम् अजिलान्तरिक्षत्वासहिष्णोर्योः समप्रददां पदव्यां मेदिसाहोत्रादः लोका अकल्पयन् स्वाहा जलवरखैण हरिकादेवा जगन्मातान् बलं वसन्तो सिद्ध्याकृत्वमिदमः सरन्तरि स्वाहा स्वाहा ॐ सप्तास्यादन्परिधि सप्तासमितः कृतः दैवाजति जगन्नन्दन्वान औपदन्यं वरदां वासं स्वाहा ॐ जगन्नेन जगन्नामय जन्तदेवा स्थाने धर्माणि प्रथमान्यः सन्नः ते अनागमहिमानः स्वाहा ॐ अदिव्याः सम्प्रेताः प्रातव्येन साच्चभ्यसवाकारमाणाः समग्रेदान्तस्याविष्ठु त्रिमृत्युमेति नान्यः पन्था विद्यते जातामत्यस्य देवा जानमग्रे स्वाहा महादित्यवर्णान्तमसा परस्तात्तं तमेव वेदवादे मृत्यो मे तीनान्यः पन्था विद्यते यणायनः स्वाहा प्रजापतिस्तरदे गर्भे अन्तर्जायमानामौतभिजायत जो
योनि परिपश्यन्ति जो धीरात् समय जो भो देवेभ्यः आदावति जो देवानां पुरोहितः पूर्वज देवेभ्यो जातो नमो रुचाय ब्रह्माय स्वाहा रुचं ब्रह्मञ्जनयन्तदेवन्तप्रो तस्मैवं ब्रह्मणो विद्यादस्य देव वसन्त्वदे स्वाहा ॐ श्री लक्ष्मी सावधनिया बहुरात्रे पास नक्षत्रोणीरो पावस्वीना विरातमहं श्रीयण्डियाणामयगाणः सर्वलोकमयगाणः स्वाहा इति द्वितीयोऽध्यायः शिवार्पणमस्तु तादेन्द्रेण जयदात साधवां जयो नर इकुवस्तेन कृष्णः स्वाहा ॐ स इकुवस्ते शनिगङ्गिर्विवसे सद्गुरुष्टानिच्छोमभावाः सचिवधन्वा प्रादेवेदस्तातः स्वाहा ॐ प्रस्पदे परिदेयाराधेनो हर्षामितरा अपवादमानः प्रबन्धत्सेनो मम्रेणो झूताजयन्नक्षमा कौमिद्यवितारदान्नाम स्वाहा ॐ बलविघ्नाय स्तवेरः प्रवेरः सहस्वान्माजः सामान ग्रह अभिवीयो अभिषको जाधेन्द्रवृन्ददिष्ट गोवितः स्वाहा ॐ गोद्रविदं गोविदं वज्रवाहञ्जयन्नमजमः इदमङ्गो मजमः ब्रह्मेण दूधो जयन्नक्ष्मा कविद्यवीरदाः स्वाहा ॐ हरि ॐ महा ॐ इदं देवो संघो रवदवं स्वाहा ॐ यद जजमानस्य गोत्रविदं दोविदं वज्रवाह जयन्तमज्मभ्रेण तमोजसा इमग्गो सजाता अणुवीरः इद्वमिन्दको सखाय अणसको रवद्वं स्वाहा हरि ॐ अभिगोत्राणि सजामानो दयो वीरः सदामन्यो नित्युश्चवनः स्वाहा वेदनाकाडिद्योष्माकं दोषेण अवधो प्रयजो स्वाहा इंद्र आसन्नेदो प्रद्वादे दक्षिणा जगन्नाः पुर एदोष महादेव सेनानामभिवाञ्जदेन मरुदो जन्वग्रामः स्वाहा ॐ इन्द्रस्य कृष्णो वामनस्य आदित्यानां मरुदाग्रसर्दग्रमः महागणजाम्बगणस्यानाङ्गदेवानां जयतामदस्तातः स्वाहा ॐ त्वरगाय भगवन्नानि द्वां निस्त्वनां मकानां मणभ्यज पुत्रेदान्वादिनां वादिनां नद्रदां जयन्तवोगाः स्वाहा ॐ अस्माकमिन्द्र सम्प्रदपदः रघो देवा तदा एको स्वाहा ॐ अमिगान्यदां प्रपिलोके भयन्ते गृणाः सचन्नं स्वाहा ॐ अवसस्ता परदा परदा सर्वेति सङ्कोत
गच्छाम मित्राम प्रवच्यम गच्छाम दैव उग्रस्य सदबाहुनः दृक्ष्याः जथानः स्वाहा हरि ओम असद सदामरदः परे दिवे गदस्तः असो सम्प्रभुतं ब्रह्मङ्गलः परेति भव्येदिमान ओजसा स्मृतमानः तम् अतरः तमसा पव्रतवानः जथापि अनन्यो अनन्य न जानः स्वाहा ॐ द्रवाणः सन्तान कुमार अस्विखवः स्वाहा ॐ तन्नो इन्द्रो बृहस्पतिर्हदते सर्व जजतो विश्वाः सर्व जजतो स्वाहा हरि ओम तन्नो अग्ने बृहस्पतिर्हदते सर्व जजतो विश्वाः सर्व जजतो स्वाहा ॐ वैर्माणि चल हरि ओम महा ओम गणानंदवा गणपति गो मय प्रियानंदवा प्रिय गति गो मय निधि नंदवा निधि गो मय बदोमा आहमयानि गुणवा जासि गदम्मा स्वाहा ओम अम्बे अम्बे गंगालगे नमानि यदि कस्तनाः सत्य सवागा सुभद्रिकां काम्बैलमोजयिनी महास्वाहा हरि ओम अम्बे अम्बे गंगालगे मालगे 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 नमानि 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 अधिकसना अधिकसनः सदत्य स्वागा सुभद्रिकां काम्बैलमोजयिनी महागां पीलवासिनी स्वाहा हे प्रजापति देवाय मंत्रः स्वाहा ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातः सगोमिको सर्वद्वाक्यदिशदसाङ्गलमः स्वाहा अद्भ्यासं प्रेरः भ्रतव्यैरसात् विश्वकर्मणः समग्रतान्तस्य तस्याविष्टाति भृगुमे दिनान्यस्य मेतस्य देवा जानमग्रे स्वाहा ॐ आदोजिजानो मृगवो नवीमो गणागणासो मनसर्गणी नमः संक्रन्दनो निमिख एकवीरः स्वाहा ओम तन्नो अग्ने बृहस्पतिर्वायो देवलं चारो देवानां परोहितः पूर्वज देवानां परिहिते स्वाहा ओम भुवः स्वाहा ओम भुः स्वाहा ओम स्वाहा ओम नमस्ते स्वाहा ओम नमस्ते स्वाहा ओम यावदेन्द्रशिवा अनुरघोरामावगासी तयानस्तन्वा संगमया गिरिसंदाविजाकसी स्वाहा ओम हरि ओम माये देने जामि गिरिसंदास्ते विपर्कस्तः शिवांगिरिदुरांगुरुमाय गोसीहि जगतः शिवेन व्रत साक्षात् गिरि साक्षात् वदामसि स्वाहा
ॐ नमोऽस्तु नीलग्रीवाय सहस्राक्षाम्यूढे अस्य हस्तानोऽभ्येभ्यो नमः स्वाहा हरि ॐ मानस्तो महामानो महान्तमान अर्भकान्तच्छेदं महामानवदेहि पितरो महानमतमः प्रियास्तन्वरुद्ररीरिका स्वाहा ॐ मानस्तगेन नयमान आयोगे मानो गगमानो अस्वगुरीरिका मानो भीरानद्रभाविनो वदीरे कविकविन्दः सत्वामित्वा हवामहे स्वाहा नमो हिरण्यबाहवे सेनादिशाञ्चपतये नमः स्वाहा नमोभ्यो हिरिकेश्वाय पशूनां पतये नमः स्वाहा नमस्यार्याय सिंहपतीनां पतये नमः स्वाहा नमो हरिकेशाय व्याधिने दुष्टानां पतये नमः स्वाहा नमो पवृषाय व्याधीनां पतये नमः स्वाहा नमो व्याधिपतये जगदां पतये नमो नमः स्वाहा नमो रुद्रये निकिद्रेणाक्षाणां पतये नमो नमः स्वाहा नमो श्रेयहन्त्येनां पतये नमः स्वाहा नमो नमो रोहिताय स्पदये वृक्षां पतये नमः स्वाहा नमो नमो भवे वरीखित्यानां पतये नमः स्वाहा नमो उष्णेगेण विद्यानां कक्षानां पतये नमः स्वाहा नमो उग्रक्षाय ज्ञाकिते पद्यानां पतये नमः स्वाहा नमो कृत्स्याभ्यादिने व्याधीनां पतये नमः स्वाहा नमस्तस्यायुधानां व्याधिने व्याधीनां पतये नमः स्वाहा नमो व्याधिने गभ्यो सेनाभ्याय स्वाहा नमः स्वाहा नमो वेदाय परितावनानाय पतये नमः स्वाहा नमो हेते परिदे सूर्याणां पतये नमः स्वाहा नमो हरिकेशाधिपतये कर्ष्टारहणानां पतये नमः स्वाहा नमः क्रियादिभ्यो व्यजराजिभ्यो गुणातां पतये नमः स्वाहा ॐ नमो दिव्यो शस्त्रिभ्यो विक्तात्मनां पतये नमः स्वाहा नमो उष्णीक्षीणे गिरिशरागम्बानां पतये नमः स्वाहा नमः मध्यो धन्वासिभ्यां नमद्यो स्वाहा नमः आसमदिभ्यः प्रतीक्षाश्वराणां पतये नमः स्वाहा नमो अभ्यभ्यो वस्तद्भ्यश्चवे नमोभ्यो स्वाहा ॐ नमो विश्वेभ्यो विश्वादिभ्याय नमो नमः स्वाहा नमोऽस्तु सर्वेभ्यो सद्भ्यश्चवे नमः स्वाहा सेनाभ्य आशिष्याश्चवे नमो नमः स्वाहा नमस्तेभ्यो ध्वन्याश्च नमो नमः स्वाहा नमस्ताभ्यां प्रजापति स्वहो नमो नमः स्वाहा देव्यो नमः पतये नमो नमः स्वाहा नमः व्याधिभ्यो नमः वद्भ्यो यन्ति वश्वा नमो नमः स्वाहा नमस्ते नमो नमः स्वाहा नमोभ्यो गणपति
वेदपतिभ्यो नमः स्वाहा नमो वेदेभ्यो विश्वरूपेभ्यो नमः स्वाहा सेनाभ्यासेनाप्तिस्वायश्च नमः स्वाहा ऋक्सेदेभ्यो सदभ्यश्च वैष्णवः स्वाहा नमः दुष्टाभ्यां शीतक्षवे नमो नमः स्वाहा नमो पद्भ्यो स्पीष्वस्तवे नमो नमः स्वाहा नमस्तभ्यो वरिश्रीतवे नमो नमः स्वाहा नमो बकुलुषाय भ्याधिजानां पदये नमो नमः स्वाहा नमो विद्युभ्यो नवत्सवे नमो नमः स्वाहा नमो सेनाभ्यो मुग्रायश्चभ्यो नमो नमः स्वाहा यश्चभ्यो पसीपत्यायश्च वे नमो नमः स्वाहा नमो दिव्ये भवाय स्वाहा ॐ नमो भवाय च रुद्राय च स्वाहा ॐ नमः शिवाय च वसुपतये च स्वाहा नमो नीलग्रीवाय च श्रीकण्ठाय च स्वाहा नमो कपादिने स्वाहा नमो सहस्राक्षाय व्याधिने च स्वाहा नमो गिरिजाय कपत्तिने स्वाहा नमो व्यूढे पदे नानाम्ये स्वाहा नमो हिरण्याय बाणाय स्वाहा नमो भावदेन सिद्ध्यानन्दे नमो नमः स्वाहा नमो वादिने वद्यावद्यावद्यानां नमो नमः स्वाहा नमो ग्रेवद्याय प्रथमाय नमः यजाय स्वाहा नमो सेनावे गिरिजाय नमः नमः स्वाहा नमो गिरिधराय सीनाभ्यां नमः स्वाहा नमो व्यावस्याय नमः नमः स्वाहा नमस्तेभ्यो दतिचराय नमः स्वाहा नमो ज्येष्ठाय कनिष्ठिकाय नमः स्वाहा नमो पूर्वाचाय त्यादानन्द्यै स्वाहा नमो मध्यव्याजाग्रव्याय नमः स्वाहा नमो जातव्याजनाबुद्धिभ्या नमनाय स्वाहा नमो शेषा प्रजापत्यान्याय स्वाहा नमो यमाय तक्षिप्रत्यक्षमाय नमः स्वाहा नमो सेनाभ्यां प्रद्यमानाय नमः स्वाहा બબે દાણા અંગૂઠામાં દબાવવાના આમ હોમવાના તમારી બાજુ હો હા મારી બાજુ આમ કરીને નીચે હા આમાં હોમવાના આમાં પડવા જોઈએ આગળ આવી જાય અને બે દાણા બાર જે કોડિયા મૂક્યા છે ને ઓમ અગ્નય થાળી લઈ લો આગળ ઓમ અગ્નય સ્વિસ્કૃતાય સ્વાહા ઇદમ અગ્નય સ્વિસ્કૃતાય નમઃ ન્યા ખંચરી રાખો બધા હા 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 આમાં ઓમ ખાલી બે દાણા જ દબાવવાના બે ચાર દાણા જ બાકી રાખવાનું બાકીનું બધું દવા દે હા ચાલો જઈ જાવ મને એમ કે 3-4 વાર કહેશે તમે 10-15 વાર હવન કરો ને ત્યારે પ્રેક્ટિસ પડે કેવી રીતે કરવું શું ન કરવું એમ ભગવાન કરે ને એવું ઓમ ભુવ સ્વાહા ઓમ સ્વ સ્વાહા ઓમ અગ્નય સ્વાહા ઓમ અગ્નય સ્વાહા ઓમ અગ્નિ સેવે સ્વાહા ઇદમ અગ્નિ સે નમઃ ઓમ ભૌમાય ઓમ ચંદ્રમસે ઓમ પ્રજાપતયે નમઃ પેલા આहुति પ્રજાપતિની છેલ્લી આहुति પ્રજાપતિની પાણીની ચમચી પકડી રાખો હસ્તે જળમાં જાય ઇતિ શ્રી લઘુરુદ્ર પૂર્ણાહુતિ સમીપે પૂર્ણાહુતિ હોમમ ચ કરીશે પાણીની ચમકી દો આ સૂચિમાં ઘીનું ટીપું પાડો એની ઉપર શ્રીફળ મૂકો શ્રીફળને ચાંદલો કરો કુટુંબ પરિવાર આજુબાજુમાં આવી જાઓ દીવડા જગમગ જગ ધાય આરતી પાર જ્યોતિર્લિંગની ધાય આરતી પાર જ્યોતિર્લિંગ
દીવડા જગમગ જગમગ થાય આરતી ગંગા મૈયાની થાય દીવડા જગમગ જગમગ અય હરે હું તો લાવ્યો છું ફૂલડાની હાર હારે હું તો લાવ્યો છું ફૂલડાનો હાર હારે તમે ફેરો તો આનંદ થાય હારે ફેરો તો આનંદ થાય દીવડા જગમગ જગમગ થાય હે હારે હું તો લાવ્યો છું દીવડાની જો હારે હું તો લાવ્યો છું દીવડાની જો હારે તમે આરતી શિકારો તો આનંદ થાય દીવડા જગમગ જગમગ થાય આરતી બાર જ્યોતિર્લિંગની થાય દીવડા જગમગ જગમગ થાય દીવડા જગમગ જગમગ કર્પૂર ગૌરમ કરુણાવતારમ સંસાર સારમ ઉદ્ગેન્દ્રહારમ સદા વસંતમ નદ્યારવિંદ ભવમ ભવાની સહિતમ નમામિ મંગલમ ભગવાન વિષ્ણુ મંગલમ ગરુડધ્વજ મંગલમ પુંડરીકાક્ષ મંગલતનો હરિ સર્વમંગલ મંગલ્યે શિવે સર્વસાધિ શરણે ત્રંબકે ગૌરી પાણીની ચમચી ચડાવી દો જલે શીતલીકરણમાં આરતી ઉપરથી પાણી ચડાવી દીધા પછી જમણા હાથથી ભગવાનને આરતી આપો દેવ વંદનમ ચારે દિશામાં આપો આકાશે પાતાળે સર્વદેવ વંદનમ તમે લઈ લો આરતી આત્મા કલ્યાણ આત્મા અભિવંદનમ આરતી નીચે મૂકી તમે